ओं श्री परमात्मने नमः। भवतो श्रीविष्णुसहस्रनामसूत्रं यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमः तस्मै विष्णवे प्रभविष्णवे नमः समस्तभूतानां विभूताय विभूतेः अनेकरूपरूपाय विष्णवे प्रभविष्णवे वैशम्पायनवाच। श्रोत्रधर्माणि सुषेण पावनानि च सर्वशः युधिष्ठिर सन्तनवं पुनरवावेशतः। युधिष्ठिरोवाच किमेकं देवतं लोकं किं वाप्यं प्राणमस्तु बन्धं कं तमसिद्धं सुबन्धं किं कर्मचन्द्रं मानवासवं कुधर्म सर्वदानां भवत परममत किं जपनु जन्तुर्जन्म संसारवन्दना। भीष्मवाच जगत्प्रभुं देवदेवानन्दं तव नाम सहस्रणपुरुषततोदितमेव ध्यानत्वनमसं च यजमानतमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकादस्त्यं लोकादख्यं सुगणितं सर्वतुरादिगोगतमन्यं सर्वमङ्गलोकानां कृतवर्तनं लोकनाथं भवतं सर्वभूतभवमहेशं सर्वधर्माणां सर्वधिगतमं च भक्त्या पुनरीकायकिं तवरीच निरसदा परमं ज मत ज परमं ज महतव परमं ज महत्परं परमं ज प्रायणं पवित्राणं पवित्रं ज मङ्गलानां मङ्गलं दैवतं देवतानां च भूतानां च भूता जातसदानि भूतानि भवन्त्यादि जुगागमे तस्मिन् च प्रलयं यान्ति पुनर्भवद्वक्षयं तस्य लोकप्रधानस्य जगन्नाथस्य पुत्र विष्णुनाम सहस्रं विष्णु पापभयं जाने नमानि गुणानि विख्यातानि महात्मनो ऋषि परिहितानि तानि वक्ष्यामृते। ॐ विश्वं विष्णु वषट्कारो भूतर्भव्य भवत्प्रभो भूत गोभूत भोभावो भूतात्मा भूतभावना भूतात्मा परमात्मा च मुक्तानां परमागति अव्यय पुरुषसाक्षी क्षेत्रज्ञमक्षरवच युग युग विधान्यता प्रधान पुरुषेश्वर नरसिंह वपु श्रीमान् केशव पुरुषोत्तम सर्व सर्व शिव साधु ताणो भूतानिधिरवयः सम्भवो भावनावर्ता प्रभवभूषर स्वयंभू सम्रादित्य पुष्कराख्यो महासनो नादिनिधनदाता विधाता दातृतम अप्रमेयो ऋषिकेशो पद्मनाभो अमरो प्रभु विश्वकर्मा मनुतुष्टा स्तविष्टवितरो आग्राय शाश्वत कृष्णो लोहिताख्य प्रतर्धन प्रभुतस्त्रिपुधाम पवित्रं मङ्गलं परम्। ईशान प्राणदो प्राण ज्येष्ठश्रेष्ठ प्रजापति हिरण्यगर्भभूगर्भ माधव मधुसूदन ईश्वर विक्रम मेधा विक्रम अनुगम दुरादर्श सुरेश शरणं सर्व विश्वरेधा प्रजापसम्पेश्वर अज सर्वेश्वर सिद्ध सिद्धि सर्वादृशुत प्रशाख प्रेमात्मा सर्वजीव निश्रदा वसुर वसु मना सत्य समात्मा समेत सममग पुनरिघाख्य उषकमा उषाकृति रुद्र बहुशिरा भ्रू विसर्जने सुशेषभा अमृत शासस्थाणु वरारो महात्मा सर्वग सर्वजनाभिषेक सनतनात्मा वेद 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 वेदांग वेद लोकादक्ष सुरादक्ष धर्मादक्ष कृतार्थ चतुरात्मा चतुर्भ्य चतुर्दंत सर्व राजेश वचन उदास वैष्णव राजेश नव विजय यथा विसर्जने पुनर्वसो केन्द्र वामन प्रांशु रमगसु चिरुचित अतेन्द्र संग्रह जम जम विद्य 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 सदा जोगी विरहा माधव महाशक्ति महादति महादति मनुष्य सर्वपशुमन्मात्मा महिषासो महिषासिनिवासो सङ्गति अनिरुद्ध श्रानन्द गोविन्दम परिचित मनोज बनाउँछ हिरण्डावसपद्मनाभ प्रजापति गुरु तम धाम सत्य सत्य पराक्रम निमिष अनिमिष सर्वाचार अग्रणी ग्रामन्याय समन्वय शरण सहस्रमदा विषात्मा सहस्राख्य सर्वावर्तन विषात्मा संप्रमर्दन संपर्क धरणीधराम सुप्रसाद प्रसन्नात्मा विशत्रो सुप्रसाद प्रसन्नात्मा विशत्रो विश्वभो सत्कात सत्कृत साधुजन नारायण संज्ञा परमात्मा विशेष सिद्धार्थ सिद्ध सर्वसंख्य परमात्मा सिद्धार्थ सिद्ध संकल्प सिद्ध सिद्ध साधन उषाय वृषभ विष्णु वृषभावसुधर वर्तमान विविध सागर सुबुधुरमाय सुनगर्भ प्रकाशन प्रकाश चन्द्र सुभास्कर अमृतं सर्वभानु सतबिन्दु सर औषधं जगत चतु सत्यधर्म सत्यधर्म पराक्रम भूतर्भव्यवनाथ काम काम काम। दुर्गादेवी नैकमायो महाजनो भक्तरूपस्य तरूपस्य सहस्रानन्तजेते इष्टविष्ट शिष्टेश गणेश अचित प्रतित प्राण प्राणवासवानुज पाङ्निधिरधिष्ठानम प्रमोद सुशिष सन्दवायुवान वासुदेव प्रभानु राधिदेव पुरन्दर सगणर तारासुर सौरी जनेश्वर अनुकूल सदापति पद्म पद्म निवेक्षण पद्मनाभ अरविन्दाख्य पद्मगर्भ मरे पद्मगर्भ शरीर दुगधात्मा महागरुडध्वज अतुल सर्वविम समजज्ञ हरि सर्वलक्षण लक्षण लक्ष्मी समिति जय विख्यात मार्ग हेतु दामोदर स महीधर महाभाग भगवान मुतासन उपभोग्य परमेश्वर करणं करणं कर्ता व्यवसाय व्यवसाय परदे परमष्ट पुष्ट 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 राम धर्म वैकुण्ठे पुरुष प्राण प्राणव प्राणव पुत्र हिरण्य गर्भ शत्रुघ्न ऋतु सुदर्शन काल परमेश्वर परेन्द्र उग्र संपत्सर दक्ष विश्राम विश्राम विषदक्षिण विस्तार स्थावर तणु प्रमाण बीजमय अर्थ अनर्थ मार्ग समाग मानन अन्य विनष्ट विष्ट नक्षत्र नम नक्षत्र क्यम क्यम समय न यज्ञ जामय सगत सदां सदाङ्गदे सर्वस्य मुक्तात्मा सर्वज्ञानमुत्तमं सुहृद सोमक सोम सुगत सुगत मनोहर जित गुरु अभिज्ञाता सहस्रांत आदिदेव महादेव देव स देव गुरु गुरु उत्तर उत्तर ज्ञान प्रार्थना शरीर गुरु उतभुक्ता कवीन्द्र गुरु दक्षिण समप अमृत समप समपुरजित पुरजित विनय ज सदा सन्ना दासां सतदेव विनय दासकं अपनिन्द्र दान मदन शुभव्यसिता मित्र प्रमोदन आनन्द नन्द नन्द सतत महर्षि कपिला जय गुत शुभ गुप्त चक्र गदाधर वरुण वारण वृक्ष पुष्कराख्य भगवान भगवानन्द बलमाळ्याळायत आदित्य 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 सहित सदम सुतर्ण सुतनाखण्ड सुतार व्यास वाचस्पति सन्यास शुभाङ्ग शान्ति रस गोहित गोपति गुप्ता सौभाग्य अनिवार्य निवृत्तात्मा निवृत्तात्मा सिद्ध श्रीनिधि सिद्धि भावन सिद्धर शिखर सख्य शङ्कर गणेन्द्र विजितात्मा विद्यात्मा सर्वत्र सिद्धात्मा सिद्धन अमृत अनिरुद्ध अप्रतिरथ कामदेव कामी वेदान्त धनञ्जय ब्रह्मण्या ब्रह्म ब्रह्म विवर्धन ब्रह्म ब्राह्मण ब्रह्म विश्वमूर्ति महामूर्ति अनेकमूर्ति अनेकमूर्ति विश्वमूर्ति महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त सतमूर्ति सतानम ऐकनैक सर्वकः किं जगत्पनुत्तमं लोकबन्धु लोकनाथ माधव भक्तवत्सल सुवर्णवनमराङ्गरामि सर्वसुतं तेजोधर सुंदर सुंदर धनुर्धर धनुर्गत दण्ड अपराजिता नमो। ଆଉ ଦେଖୁଛ ନା କୋଉଠି ଚକୋଲେଟ ଖାଇଲେ କେମିତି ହଉଛି।